अथ प्राधानिकं रहस्यम्। ॐ अस्य श्रीसप्तशतीरहस्यत्रयस्य नारायणऋषिरनुष्टुप्छन्दः। महाकाली महालक्ष्मी महासरस्वत्यो देवता यथोक्तफलप्राप्त्यर्थं जपे विनियोगः। राजोवाच भगवन्नवतारा मे चण्डिकायास्त्वयोदिताः। एतेषां प्रकृतिं ब्रह्मन् प्रधानं वक्तुमर्हसि। आराध्यं यन्मया देव्या स्वरूपं येन च द्विज। विधिना ब्रूहि सकलं यथावत् प्रणतस्य मे। ऋषिरुवाच इदं रहस्यं परममनाख्येयं प्रचक्षते। भक्तोऽसीति न मे किञ्चित्तवावाच्यन्नराधिप। सर्वास्याद्या महालक्ष्मीस्त्रिगुणा परमेश्वरी। लक्ष्यालक्ष्यस्वरूपा सा व्याप्य कृत्स्नं व्यवस्थिता। मातुलुङ्गं गदां खेटं पानपात्रं च बिभ्रति। नागं लिङ्गं च योनिं च बिभ्रति नृपमूर्धनि। तप्तकाञ्चनवर्णाभा तप्तकाञ्चनभूषणा। शून्यं तदखिलं स्वेन पूरयामास तेजसा। शून्यं तदखिलं लोकं विलोक्य परमेश्वरी। बभार परमं रूपं तमसा केवलेन हि। सा भिन्नाञ्जनसङ्काशादंष्ट्राङ्कितवरानना। विशाललोचना नारी बभूव तनुमध्यमा। खड्गपात्रशिरःखेटैरलङ्कृतचतुर्भुजा। कबन्धहारं शिरसा बिभ्राणा हि शिरस्रजम्। सा प्रोवाच महालक्ष्मीं तामसी प्रमदोत्तमा। नाम कर्म च मे मातर्देहि तुभ्यं नमो नमः। तां प्रोवाच महालक्ष्मीस्तामसीं प्रमदोत्तमां। ददामि तव नामानि यानि कर्माणि तानि ते। महामाया महाकाली महामारी क्षुधातृषा। निद्रा तृष्णा चैकवीरा कालरात्रिर्दुरत्यया। इमानि तव नामानि प्रतिपाद्यानि कर्मभिः। एभिः कर्माणि ते ज्ञात्वा योधीते सोष्णुते सुखम्। तामित्युक्त्वा महालक्ष्मी स्वरूपमपरं नृप। सत्त्वाख्येनातिशुद्धेन गुणेनेन्दुप्रभन्दधौ। अक्षमालाङ्कुशधरा वीणापुस्तकधारिणी। सा बभूव वरा नारी नामान्यस्यै च सा ददौ। महाविद्या महावाणी भारती वाक्सरस्वती। आर्या ब्राह्मी कामधेनुर्वेदगर्भा च धीश्वरी। अथोवाच महालक्ष्मीर्महाकालीं सरस्वतीं। युवां जनयतां दिव्यौ मिथुने स्वानुरूपतः। इत्युक्त्वा ते महालक्ष्मीः ससर्ज मिथुनं स्वयं। हिरण्यगर्भौ रुचिरौ स्त्रीपुंसौ कमलासनौ। ब्रह्मन् विधे विरिञ्चेति धातरित्याह तन्नरम्। श्रीः पद्मे कमले लक्ष्मीत्याह माता च तां स्त्रियम्। महाकाली भारती च मिथुने सृजतः सह। एतयोरपि रूपाणि नामानि च वदामि ते। नीलकण्ठं रक्तवाहुं श्वेताङ्गं चन्द्रशेखरं। जनयामास पुरुषं महाकाली सितां स्त्रियम्। सरुद्रः शङ्करस्थाणुः कपर्दी च त्रिलोचनः। त्रयी विद्या कामधेनुः सा स्त्री भाषाक्षरा स्वरा। सरस्वती स्त्रियं गौरीं कृष्णं च पुरुषं नृप। जनयामास नामानि तयोरपि वदामि ते। विष्णुः कृष्णो हृषीकेशो वासुदेवो जनार्दनः। उमा गौरी सती चण्डी सुन्दरी सुभगा शिवा। एवं युवतयः सद्यः पुरुषत्वं प्रपेदिरे। चक्षुष्मन्तोऽनुपश्यन्ति नेतरे तद्विदो जनाः। ब्रह्मणे प्रददौ पत्नीं महालक्ष्मीर्नृपत्रयीम्। रुद्राय गौरीं वरदां वासुदेवाय च श्रियम्। स्वरया सह सम्भूय विरिञ्चोण्डमजीजनत। बिभेद भगवान् रुद्रस्तद्गौर्या सह वीर्यवान्। अण्डमध्ये प्रधानादिकार्यजातमभून्नृप। महाभूतात्मकं सर्वं जगत्स्थावरजङ्गमम्। पुपोषपालयामास तल्लक्ष्म्या सह केशवः। सञ्चहार जगत्सर्वं सह गौर्या महेश्वरः। महालक्ष्मीर्महाराज सर्वसत्त्वमयेश्वरी। निराकारा च साकारा सैव नानाभिधानभृत। नामान्तरैर्निरूप्यैषा नाम्ना नान्येन केनचित्। ॐ इति प्राधानिकं रहस्यं सम्पूर्णम्। ॐ श्रीजगदम्बार्पणमस्तु।